सप्तविंशस्तबकः ప్రచండచండీ శిఖరిణీ వృత్తం దశమహావిద్యల్లో ఇది రెండవది. విధున్వంధాంతాని ప్రతిదిశమధర్మం పరిహరన్ శ్రియం వ్యాతన్మానः సపది శమయన్ దుఃఖపటలం सहस्राराम्भोजे द्रवमसदृशं मे प्रजनयन् प्रचण्डायश्चण्ड्यः सितः सितलेशो विजयते। अरीणां शीर्षेषु ज्वलितदवकीलेन्द्रसदृशं विनम्राणां शीर्षेष्वमृतकरबिम्बेन तुलितं विरोधिध्वान्तानां तरुणतरणिप्राभवहरं प्रचण्डायश्चण्ड्यश्चरणमसतां हन्तु विभवं भजे भासां शालां निखिलधिषणानां जनिभुवं बलानामाधात्रीं निखिलभुवनेन्द्रस्य दयितां भजन्ते यां गीतैः मधुसमयमाद्यत्पिकवधू कलालापाहृद्यैः हयवदन पङ्केरुहदृशः ज्वलन्ती तेजोभिः महिषमथनीया तव तनुः लसन्ती लावण्यैः गिरिशरमणीया तव तनुः विना क्रोधप्रीति न किमपि तयोर्भेदकमभूत् तयोराद्या दुर्गा भवति ललितान्या मुनिनुते। सहस्रं भानूनां भवति दिवसानामधिपतेः सहस्रं शीर्षाणां भवति भुजगानामधिपतेः सहस्रं नेत्राणां भवति विबुधानामधिपतेः सहस्रं बाहूनां भवति समये हैमवति ते। प्रसन्नो वक्त्रेन्दु न च नयनयोः कोऽप्यरुणिमा न कम्पो बिम्बोष्ठे स्मितमपि लसत्काशविशदं सरोजाभः पाणिः किणविरहितः कोमलतमो ज्वलच्छूलं त्वासि जननि तव शुम्भाय भयदं वधे शुम्भस्यासीत् तव जननि या काचन तनुः दधानाव्याः शक्तिः शशिकिरणसारोपमरुचिः इमां ध्यायं स्मरहर सखि व्याकुलमिदं मनो मे विश्रान्तिं भजति भजतां कल्पलतिके। यदि त्वं संहारे पटुरसि सवित्रित्रिजगतः तदेतत्त्वां याचे सरसिरुहगर्भादिविनुते इमे मे पाप्मानो भगवति नदन्तो बहुविधाः तदेषु प्रख्यातं प्रतिभयतमं दर्शय बलं विबोधेरक्रोधात् कनककशिपो अब्धितनया कुचाग्राक्रोलीढैरतिशितशिखैः यः किल नखैः त्वया दत्ता शक्तिः नरहरिशरीराय जगतां विनेत्रे पुंसि स्मै स जननि रणरङ्गस्थलरमे अजेयः त्रैलोक्यप्रकटितपताकः फलभुजां बिडौजायत्कारागृहपरिचयी पङ्क्तिवदनः सहस्रारां साक्षाद्धृतनरशरीरं तम् अजयत् तवैवावेशेन प्रियपरशुरम्बद्विजशिशुः त्वदीया सा शक्तिः सकलजगदन्तेऽप्यनलसा पुरा कार्यस्यान्ते तनयमयि हित्वा नृपरिपुम् अवीक्षत्कात्सुत्स्थं दशमुखकुलोन्माथविधये सहस्रांशुं हित्वा शशिनमिव घस्रे गलति भा ह्रुते लोकव्राते भगवति भवत्वैव स पुरा हरिः कीर्तिं लब्धुं चतुरमतिरायाति समये। तया लोकत्राणे जननि रचिते राक्षसवधात् यशो वाप्तुं विष्णुर्मिलति च कुतोऽप्येष निपुणः। स्वरूपं ते वज्रं वियति रजसां सूक्ष्ममहसा मुपाधिष्टे सोमो भवति च पलाकापि तनुभा। आरुद्धा ते व्याप्तिः बलमखिल दत्तं बलनिधेः सहस्रांशस्वस्य प्रभवसि समस्तस्य च शिवे। यतः कालव्याजात् पचसि भुवनं वैद्युतमहः प्रभावात् कालीं त्वामयि विदुरतः पण्डितवराः। प्रभो शस्त्रं भूत्वा दहसि यदरीन् वज्रवपुषा प्रचण्डां चण्डीं तद्भगवति भणन्त्यक्षयबले। अयि त्वामेवेन्द्रं कथयति मुनिः कश्चिदजरे त्वया शस्त्राढ्यं तं भणति तु परसत्त्वविदृशिः। युवां माता पुत्रौ भगवति विभाज्यौ न भवतः ततो धीनां द्वेधा विबुधजनगोष्ठीषु गतयः। विकुर्वाणा विश्वं विविधगुणभेदैः परिणमत् विधुन्माना भावान् भुवनगतिरोधाय भवतः। वितन्माना शर्वं चलवदचलं काचिदवितुं विचिन्माना जन्तुः कृतलवमपीशा विजयते। प्रभाभानो यद्वद्भवसि सकलस्यापि तपनि प्रचण्डा शक्तिः सत्यखिलभुवनेशस्य तपतः। सुधांशोः ज्योत्स्नेव प्रमदयसि चेतः प्रविशतो भवन्ती भूतादिः दहरकुहरं मोदलहरी। प्रचण्डा गौरी वा त्वमपि वसुरुद्रार्कविनुते स भीमः शम्भुर्वा विभुरभयदः पादसुहृदां। तयोरेकं रूपं तव सह विभो खेलति महत् त्वमुष्मिन्नाकाशे धवलमहसि क्रीडति परम्। विभक्ताया द्वेधा त्वमसि गगने शीतमहसः तथा रम्ये बिम्बे ज्वलितललितस्त्रीतनुविधा। तयोः ब्रूहीशाने जननि कतमा मे जननभूः पुरा जन्मन्यासीद्विकटमथवोग्रैव सुषुवे। दृशोर्भेदादृष्टेर्न भवति भिदा कापि करयो न भेदाद्भिन्नं स्यात् कृतमभिविमान्यैकवशतः। भिदा तन्मोरेवं न भवति भिदायै तव शिवे वियद्देशे चण्ड्यां सितमहसि गौर्यां च भवति। तव छिन्नं शीशं विदुरखिलधात्यागमविदो मनुष्याणामस्ते बहुलतपसा यद्वितलिते। सुषुम्नायां नाड्यां तनुकरणसम्पर्करहिता बहिःशक्त्या युक्ता विगतचिरनिद्रा विलससि। उताहो तन्वङ्ग्यां भृगुकुलविधात्यां पितृगिरा तनूजेन छिन्ने शिरसि भयलोलाक्षिनलिने। यथा तेजो भीमं निजमयि यदक्षुद्रमनघं तदाहुस्त्वामम्ब प्रथितचरिते कृत्तशिरसं। हुतं धारा ज्वाला जटिलचटुले शस्त्रदहने तपस्विन्यः कायं भगवति यदाम्ब त्वमविशः। तदा तस्याः कण्ठः प्रगलदसृजकृत्तशिरसः कबन्धेन प्राप्तो भुवनविनुतः कोऽपि महिमा। निधे त्वत्तो हृत्वा भगवति न लज्जे भुवि सृजन् रसक्षोणिः वाणि त्वदमलयशः सौरभजुषः। नृपोद्य अनात्यूनोत्करमपहरन् भक्तिनटनम्। वितन्मानः तस्मै मुहुरुपहरं सेवक इव दधानाः सन्तोषं मनसि सुकवीनामतिततातरां ददानः प्रत्यग्रं विबुध सदसे भावमलघुं कुलानामुत्साहं सपदि विदधानाः शिववधू पराणां शोभन्तां जगति शिखिरण्यो गणपतेः। इति श्रीभगवन्महर्षिरमणान्ते वासिनो वासिष्ठस्य नरसिंहसूनोः गणपतेः कृत उमासहस्रे सप्तविंशस्तबकः समाप्तः।